परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। श्री गुरुभ्यो नमः। यह अस्माभिः संग्राहक वाक्य घटकम अपवाद पदार्थम ज्ञातुम येन ना प्राप्ते यो विधि आरभ्यते सतस्य बाधको भवति। इयं परिभाषा आरब्धा वर्तते। ततः प्राक् संग्राहक वाक्येन सिद्धांत कौमुद्यां क्रम विषय भवन्तः पृच्छन्तः सन् खलु। क्रमः कीदृशः इत्युक्ते प्रथमं सिद्धांत कौमुद्यां भट्टोजि दीक्षितेन संग्राहक वाक्यं निगदितं परनित्यान्तरंगापवादानां उत्तरोत्तरं बलीयः। अनेन च संग्राहक वाक्येन परनित्यान्तरंगा अंतरंगेषु मध्ये अपवादस्य सर्वतो भावेन बलवत्वं बोधितम्। उत्तरोत्तरं बलीयः अस्ति खलु। तर्हि परनित्य अंतरंगापेक्षया अपवादः बलवान्, किन्तु बलवत्वे हेतुः नोक्तः। अतः बलवत्वे हेतु प्रदर्शनाय अपवाद पदार्थ निरूपणात् प्राक् अनुमिति रूपा एका परिभाषा नागेश भट्टेन निगदिता। अंतरंगादपि अपवादो बलवान्। अत्र हेतु प्रदर्शनाय अयम् अनुमान प्रयोगः वर्तते, किन्तु हेतोः उपादानं तु नास्ति। तर्हि अनुमान प्रयोगः कीदृशः ग्रंथकर्तुः अभिमतः वर्तते। तदा भूतिकारेण तात्याशास्त्रिणा अपवादः बलवान् अपवादत्वात् इति अनुमान प्रयोगः इति भूत्यां लिखितम्। अत्र हेतुः वर्तते अपवादत्वम्। अयमेव हेतुः ग्रंथकर्तुः अभिष्टः। कथम्? अपवादः बलवान् इत्यस्मात् शब्दात् जायमाना या बुद्धि सा विशिष्ट बुद्धि वर्तते। विशिष्ट बुद्धिं प्रति विशेषण ज्ञानम् आवश्यकम्। एवं खलु। अतः इदानीम् अपवादत्व ज्ञानं पक्षतावच्छेदक ज्ञानम् आवश्यकम्। यदि पक्षतावच्छेदकस्य ज्ञानं न स्यात् तर्हि पक्षतावच्छेदकस्य पक्षे सत्वम् अस्ति न वा इति संशयः स्यात्। संशये सति पक्षतायाः
उत्थिति एव न स्यात् एवंच अनुमितिः भवितुं न अर्हेत्। तस्मात् अपवादत्व ज्ञानम् आवश्यकम्। यदि अपवादत्वं ज्ञातं चेत् यदि अन्यः अपि कोऽपि हेतुः स्यात् तदापि अपवादत्व पक्षतावच्छेदकतया अपवादत्व ज्ञानम् आवश्यकं स्यादेव। इदानीं पक्षतावच्छेदकतया यद् अपवादत्वं ज्ञातं तदेव अपवादत्वं हेतुः वर्तते। इदानीं पक्षतावच्छेदक हेतोः ऐक्यापत्तिः आगता, तदा पक्षतावच्छेदक हेतोः ऐक्येपि न दोषः। येषान्नये दोषः भवति तेषान्नये कः दोषः? उपनयवाक्यात्। उपनयवाक्यम् इत्युक्ते परामर्शः उपनयवाक्यम् उच्यते। उपनयवाक्यात् अभेद संसर्गक शाब्दबोधानुपपत्तिः। इदानीं नव्यानां नैयायिकानां नये विधेयांशे यदि किंचित अधिकम अवगाहते तादृशस्थले अभेदान्वयः भवति। घटः नीलघटः, दण्डवान् रक्तदण्डवान् इत्यादि स्थले भट्टाचार्यैः अभेदान्वयः अंगीकृतः। तस्मात् अत्र उपनयवाक्ये विधेयांशे अपवादत्वे बलवत्व व्याप्यत्वम् अधिकतया भासते इति कृत्वा बलवत्व व्याप्य अपवादत्ववान् अपवादः इति वाक्यात् अभेद संसर्गक शाब्दबोधः भवितुम् अर्हति। तदनन्तरम् इदानीं पक्षीभूतः यः अपवादः सः कः? अपवादत्व ज्ञानं जातं किन्तु धर्मिक ज्ञानं एतावत् पर्यन्तं न वर्तते। अतः अपवाद पदार्थ द्योतनाय तत्र अपवाद पदार्थम आह। तत्र इत्युक्ते संग्राहक वाक्य घटकम अपवाद पदार्थम आह। येन नाप्राप्त्ये यो विधि आरभ्यते सतस्य बाधको भवति। येन नाप्राप्त्ये यो विधि आरभ्यते सः एतावत् पर्यन्तम् अपवाद पदार्थ। सः अपवादः तस्य उत्सर्गस्य बाधकः भवति। एतावत् पर्यन्तम् आगतम्। येन इत्यत्र कर्तरि तृतीय, नाप्राप्ते इत्यत्र न प्राप्तम् अप्राप्तम् इति नय तत्पुरुष समासः। तदनन्तरं न अप्राप्तम् इति नय तत्पुरुष समासे नाप्राप्तम् इति रूपम्। तस्मिन् नाप्राप्ते अत्र नय तत्पुरुष समासोत्तरं यदि नय तत्पुरुष समासः स्वीक्रियते तदानीं नलोपो नयः इति सूत्रेण नकार लोपः प्राप्नोति। तथा च तस्मान् नुडचि इति सूत्रेण नुडागमः अपि प्राप्नोति। चेत् अनाप्राप्तम् इति स्यात्, नाप्राप्तम् इति रूपं न स्यात्। तर्हि तद्दोषवारणाय त्रिशोदरादित्वात् नयो नलोपाभावः कल्पनीयः इति अस्मिन् पक्षे समाधानम्। अथवा निषेधार्थकः नयवत् अनुबंध विनिर्मुक्तः न शब्दोपि वर्तते। तेन सह अप्राप्तम् इत्यस्य सह सुपा इति सूत्रेण समासः। अस्मिन् पक्षे त्रिशोदरादित्वात् नय घटकस्य नकारस्य लोपाभावः न कल्पनीयः भवति इति लाघवम्। एतावत् पर्यन्तम् आगतम् आसीत्। इदानीम् अत्र एकः नूतनः विषयः उच्यते। नूतन विषयः इत्युक्ते
एवमस्ति खलु? तर्हि अत्र नयर्थद्वयेन प्राप्त पदार्थ प्राप्तौ आवश्यकत्वम् उक्तं भवति। तथा सति इदानीम् अस्मात् वाक्यात् कीदृशः अर्थबोधः? येन इत्यत्र कस्मिन् अर्थे तृतीया? तर्हि येन इत्यस्य यच्छास्त्रकर्तृक प्राप्तौ अन्वयः वर्तते। यत् पदार्थस्य कर्तृता संबंधेन कुत्र अन्वयः? प्राप्तौ। अत्र नयर्थद्वयेन प्राप्तौ आवश्यकत्वम् उक्तं वर्तते। तर्हि यच्छास्त्रकर्तृकावश्य प्राप्तौ यो विधि आरभ्यते, यत् शास्त्रकर्मक विधिः, यच्छास्त्रकर्मक विधिः आरभ्यते सह विधिः तस्य उत्सर्गस्य बाधकः। तर्हि येन न प्राप्ते यो विधिः आरभ्यते इत्यस्य यच्छास्त्रकर्तृकावश्य प्राप्तौ यच्छास्त्रकर्मक आरंभणं तच्छास्त्रं तस्य उत्सर्गस्य बाधकः भवति। यतोहि आरभ्यते इति कर्मणि प्रत्ययः वर्तते खलु, तस्य कर्म वर्तते यदभिन्न विधिः। तर्हि एतावत् पर्यन्तं यच्छास्त्रकर्तृकावश्य प्राप्तौ यच्छास्त्र कर्मक आरंभणं तच्छास्त्रं तस्य बाधकम् इति वाक्यार्थः भवति। तर्हि अत्र यदि अस्य वाक्यस्य अर्थः उच्यते तदा प्राप्त पदार्थ प्राप्तौ आवश्यकत्वम् उक्तं भवति। एवं खलु? आवश्यकत्वञ्च व्यापकत्वरूपमेव। तर्हि यच्छास्त्रकर्तृक प्राप्तौ नयर्थद्वयेन व्यापकत्वम् उच्यते। एवं खलु? तर्हि इदानीं किं भवति? यच्छास्त्रकर्तृक प्राप्तिनिष्ठा या व्यापकता एतावत् पर्यन्तम् आगतम्। व्यापकता व्याप्यतांसे नित्यसाकांक्षा भवति। व्यापकतायाः व्याप्यतांसे नित्यसाकांक्षत्वात् किन्निष्ठ व्याप्यता ग्राह्या? तर्हि अपवादत्वेन चिकीर्षितं यत् शास्त्रं तादृश शास्त्रकर्तृक प्राप्तिनिष्ठ एव व्याप्यता गृह्यते। तथा सति यच्छास्त्रकर्तृक व्यापकतावती या प्राप्ति तादृश प्राप्तिमतः शास्त्रस्य यच्छास्त्रकर्तृक व्याप्यतावत् प्राप्तिमत् शास्त्रं बाधकं भवति इति परिभाषायाः अर्थः स्यात्। समन्वयः कुत्र इत्युक्ते यस्य शास्त्रस्य प्राप्तिः व्यापकता वर्तते, व्यापकतावती प्राप्ति वर्तते, तादृश व्यापकतावत् प्राप्तिमतः शास्त्रस्य व्याप्यतावत् प्राप्तिमतः व्याप्यतावत् प्राप्तिमत् शास्त्रं बाधकं भवति। समन्वयः उच्यते। इदानीं
प्राप्ति नाम का तर्हि प्राप्ति इत्युक्ते लक्ष्ये उद्देश्यतावच्छेदक संबंधः, लक्ष्ये उद्देश्यतावच्छेदक संबंधः प्राप्ति, लक्ष्ये विधेय संबंधः प्रवृत्ति इति प्राप्ति प्रवृत्त्योर मध्ये भेदः। पश्यन्तु, शुद्ध्युपास्यः अत्र यणादेशस्य प्रवृत्तिः वर्तते, प्राप्ति वा अस्ति? कुतः? यतोहि लक्ष्ये शुद्ध्युपास्यः इति प्रयोगे विधेय संबंधः, विधेयः यणादेशः, तस्य संबंधः घटकत्व संबंधः वर्तते। तर्हि लक्ष्ये विधेय संबंधः प्रवृत्तिः, लक्ष्ये उद्देश्यतावच्छेदक संबंधः प्राप्तिः। प्राप्ति पदार्थः कः? उद्देश्यतावच्छेदक संबंधः प्राप्तिः, लक्ष्ये विधेय संबंधः प्रवृत्तिः। तर्हि यत्र उत्सर्गापवाद भावः सुप्रसिद्धः वर्तते तादृशं स्थलम् आदायैव समन्वयः क्रियते। आद्गुणः वृद्धिरेचि इति शास्त्रमस्ति खलु? आद्गुणः वृद्धिरेचि इति शास्त्रं वर्तते। एतत् निष्कासयामि। इदं शास्त्रं व्यापकतावत् प्राप्तिमत् शास्त्रं भवति। वृद्धिरेचि इदं शास्त्रं व्याप्यतावत् प्राप्तिमत् शास्त्रं भवति। तर्हि यस्य शास्त्रस्य प्राप्तिः अर्थात यत् शास्त्रकर्त्रिका प्राप्तिः व्याप्यतावती भवति, तच्छास्त्रं व्यापकतावत् प्राप्तिमत् शास्त्रस्य बाधकं भवति। अत्र पश्यामः। इदानीम् आद्गुणः इति सूत्रस्य अर्थः वर्तते अवर्णात् अचिपरतः पूर्वपरयोः स्थाने गुणः एकादेशः भवति। तर्हि प्राप्ति नाम उद्देश्यतावच्छेदक संबंधः प्राप्तिः एवं खलु। तर्हि अत्र यत्कर्तृकावश्य प्राप्तौ यो विधि आरभ्यते, अनेन ग्रंथेन प्राप्त्योर उद्देश्यतावच्छेदक संबंध रूप प्राप्त्योर व्याप्य व्यापक भावः बोधितः अस्ति। आद्गुणः इति शास्त्रस्य उद्देश्यतावच्छेदकं वर्तते अजव्यवहित पूर्वत्व विशिष्टावरणत्वम्। आद्गुणः इति शास्त्रस्य उद्देश्यतावच्छेदकं किम्? अवर्णत्वम्। अच अव्यवहित पूर्वत्व विशिष्ट अवर्णत्वम्। अत्र पश्यन्तु, उपेन्द्रः इत्यत्र गुणः भवति खलु। अच वर्तते इकारः, तदव्यवहित पूर्वत्व विशिष्टः कः अस्ति? अकारः, अवर्णः। तर्हि अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकम् एवं खलु। वृद्धिरेचि इति शास्त्रस्य उद्देश्यतावच्छेदकं किमस्ति? एजव्यवहित पूर्वत्व विशिष्टावरणत्वम् एवं खलु। तर्हि अत्र आद्गुणः इत्यस्य प्राप्तिर्नाम उद्देश्यतावच्छेदक संबंधः। तर्हि उद्देश्यतावच्छेदकं भवति अजव्यवहित पूर्वत्व विशिष्टावरणत्वम्। आद्गुणः इति शास्त्रीय उद्देश्यतावच्छेदकम्।
अस्य संबंधः व्यापकत्वेन अभिमतः। तर्हि अजव्यवहित पूर्वत्व विशिष्ट अवर्णत्व संबंधः अजव्यवहित पूर्वत्व विशिष्टावरणत्वं यदि जाति रूपं नास्ति चेत् स्वरूप संबंधेन स्थास्यति। यदि अवर्णत्वस्य जाति रूपत्वम् अंगीक्रियते चेत् समवाय संबंधेन, तत्र विवादः नास्ति। तर्हि स्वरूप संबंधः गृह्यताम्, समवाय संबंधो वा गृह्यताम्, अत्र स्वरूप संबंधः गृह्यते। तर्हि आद्गुणः इति शास्त्रस्य प्राप्तिर्नाम तद्वक्तव्यम्। अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः आद्गुणः इति शास्त्रस्य प्राप्ति नाम स्वरूप संबंधः। वृद्धिरेचि इत्यस्य प्राप्तिर्नाम कथम एवं उच्यते, यतोहि प्राप्ति इत्युक्ते उद्देश्यतावच्छेदक संबंधः। आद्गुणः इति शास्त्रीयो उद्देश्यतावच्छेदकं वर्तते अजव्यवहित पूर्वत्व विशिष्टावरणत्वं, तत्प्रतियोगिक संबंध एव आद्गुणः इति शास्त्रस्य प्राप्ति पदार्थः। तर्हि आद्गुणः इति शास्त्रस्य प्राप्ति इत्युक्ते अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः। वृद्धिरेचि इत्यस्य प्राप्तिर्नाम स्वरूप संबंधः। इदानीं अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः यत्र यत्र अयम् अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः व्यापकत्वेन अभिमतः। एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः व्याप्यत्वेन अभिमतः। तथा सति यत्र यत्र एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः वर्तते तत्र सर्वत्रापि अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अस्ति। कुत्र अयं स्वरूप संबंधः अनियोगिनी अनियोगिता संबंधेन स्थास्यति। संबंधः प्रतियोगिनी प्रतियोगिता संबंधेन तिष्ठति, अनियोगिनी केन संबंधेन अनियोगिता संबंधेन। अत्र पश्यन्तु, अत्र एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंध। यदि एजव्यवहित पूर्वत्व विशिष्टावरणत्वं यत्र यत्र वर्तते सः स्वरूप संबंधस्य प्रतियोगी भविष्यति, किंतु संबंधस्य इदानीं सत्वम् अपेक्षते। संबंधः कुत्र अस्ति? तर्हि एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अनियोगिता संबंधेन अत्र देव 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 ऐश्वर्यम् इत्यत्र अकारे अस्ति। अस्ति न वा? तत्रैव ये अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अपि अनियोगिता संबंधेन वर्तते इति कृत्वा संबंधयोर मध्ये प्राप्ति रूप संबंधयोर मध्ये व्याप्य व्यापक भावः अस्ति। तथा सति यच्छास्त्र कर्तृक प्राप्तिनिष्ठ व्यापकता निरूपित व्याप्यतावत् प्राप्ति कर्तृकं शास्त्रं वृद्धिरेचि इति शास्त्रं जातं न वा? आद्गुणः
इति शास्त्रकर्तृक प्राप्तिनिष्ठ व्यापकता निरूपित व्याप्यतावत् प्राप्ति कर्तृकम शास्त्रम वृद्धिरेचि इति शास्त्रम अतः शास्त्रम व्यापकतावत् प्राप्तिमत् शास्त्रस्य आद्गुण इत्यस्य अपवादः भवति इति समन्वयः जातः। तर्हि अत्र प्राप्त्योर मध्ये व्याप्य व्यापक भावः नागेश भट्टेन बोधितः, किन्तु येन न प्राप्त्ये यो विधि आरभ्यते सतस्य बाधको भवति इति ग्रन्थस्य यदा विवरणं कृतं तदा धर्मयोर व्याप्य व्यापक भावः बोधितः वर्तते। यतो हि अग्रे एव विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्तिर्यः सामान्य धर्मः तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधः। इदानीम् अस्य ग्रन्थस्य समन्वयं कृत्वा तदनन्तरम् अत्र विचारे आगमिष्यामि। विशेष शास्त्रोद्देश्य विशेष शास्त्र पदेन अपवादत्वेन अभिमतं शास्त्रं ग्राह्यम्। अत्र अपवादत्वेन अभिमतं शास्त्रं किमस्ति? तर्हि विशेष शास्त्रम् इत्युक्ते वृद्धिरेचि इति शास्त्रं। विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्नः। विशेष शास्त्रस्य उद्देश्यं किमस्ति? एजव्यवहित पूर्वत्व विशिष्टावरणः उद्देश्यं वर्तते। स तद उद्देश्यमेव विशेष धर्मावच्छिन्नोपि अस्ति। विशेष धर्म इत्यत्र व्याप्य धर्मः। तर्हि एजव्यवहित पूर्वत्व विशिष्टावरणत्वं व्याप्यम् अस्ति न वा? कस्य व्याप्यं वर्तते? अजव्यवहित पूर्वत्व विशिष्टावरणत्वस्य व्याप्यं वर्तते। तर्हि विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्नः कः अस्ति? एजव्यवहित पूर्वत्व विशिष्टावरणः तद्वृत्ति यः सामान्य धर्मः। सामान्य धर्म इत्युक्ते व्यापक धर्मः। अजव्यवहित पूर्वत्व विशिष्टावरणत्वं। तर्हि एजव्यवहित पूर्वत्व विशिष्टावरणे अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अस्ति न वा? अस्ति। तर्हि विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्नः जातः एजव्यवहित पूर्वत्व विशिष्टावरणः तद्वृत्ति सामान्य धर्मः अजव्यवहित पूर्वत्व विशिष्टावरणत्वं तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रम् आद्गुणः इति शास्त्रम्। यतो हि अजव्यवहित पूर्वत्व विशिष्टावरणत्वावच्छिन्ना उद्देश्यता कस्य शास्त्रस्य वर्तते? आद्गुणः। तर्हि विशेष अर्थात व्यापक धर्मावच्छिन्नोद्देश्यता यस्य शास्त्रस्य तत्शास्त्रं किं कथ्यते? व्यापक धर्मावच्छिन्नोद्देश्यताक शास्त्रं। ताक बहुव्रीहि वर्तते खलु। तर्हि सामान्य धर्मावच्छिन्नोद्देश्यताक शास्त्रम् इत्यस्य अर्थः सामान्य धर्मेण अवच्छिन्ना उद्देश्यता यस्य शास्त्रस्य। अत्र प्रकृतस्थले सामान्य धर्म इत्युक्ते व्यापक धर्म। व्यापक धर्मेण अवच्छिन्ना उद्देश्यता कस्य शास्त्रस्य अस्ति? तर्हि व्यापक धर्मावच्छिन्नोद्देश्यता का शास्त्रं किं वर्तते? तस्य व्याप्य धर्मावच्छिन्नोद्देश्यता का शास्त्रं वृद्धिरेचि इति शास्त्रं बाधकं भवति। अत्र व्याप्य धर्मः एजव्यवहित पूर्वत्व विशिष्टावरणत्वं, व्यापक धर्मः अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् इति धर्मयोर व्याप्य व्यापक भावः। यतो हि यत्र यत्र एजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अस्ति तत्र तत्र अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अस्ति न वा? अस्ति। समन्वयः जातः। इदानीं प्रश्नः, विवरण विव्रीयमानयोः समानार्थकत्व नियमः वर्तते। विव्रीयमानं वर्तते येन न प्राप्ते यो विधि आरभ्यते सतस्य बाधको भवति। तस्य विवरणं वर्तते विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न
वृत्तिर्यः सामान्य धर्मः तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधः इति विवरणं वर्तते। कस्य? तर्हि विव्रीयमाणे व्यापकत्वं कुत्रोक्तम्? विवरणे व्यापकत्वं कुत्र उक्तमस्ति? धर्मे। प्राप्तिस्तु धर्मः न वर्तते खलु। प्राप्ति इत्युक्ते सम्बन्धः, सः धर्मः नास्ति। धर्मः अत्र कः वर्तते? एजव्यवहित पूर्वत्व विशिष्टावरणत्वम्। प्राप्ति इत्युक्ते एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः प्राप्ति। सः प्राप्तिः संबंध रूपः वर्तते। धर्मः उद्देश्यतावच्छेदक धर्मः वर्तते। धर्मस्तु संबंध न वर्तते। यतोहि संबंधः इत्युक्ते यः संबंधः वर्तते तन्निष्ठा या संसर्गता सा निश्चित रूपेण प्रकारता विशेष्यता निरूपिता इव भवति। किंतु धर्मनिष्ठा विषयता प्रकारता विशेष्यता एतत् उभय निरूपिता न भवति। अतः धर्मः संबंधः एकविधः न वर्तते। तर्हि पूर्वोत्तर ग्रंथ विरोधः दिख रहा है कि नहीं? न दिखा? अवगतम न वा? ग्रंथ इत्युक्ते येन न प्राप्ते यो विधि आरभ्यते अनेन ग्रंथेन व्यापकत्वं कुत्र उक्तम्? प्राप्तौ। तथा सति इदानीं यदि विवरणात् प्राक् यदि तस्य समन्वयः क्रियते चेत् यत् येन विधिः इत्युक्ते यत् शास्त्र कर्तृक प्राप्तिनिष्ठ व्यापकता निरूपित व्याप्यतावत् प्राप्ति कर्तृकं यत् शास्त्रं तच्छास्त्रं व्यापकतावत् प्राप्तिमत् शास्त्रस्य बाधकम्। समन्वयः भवितुमर्हति खलु, कोऽपि दोषः नास्ति। तर्हि व्यापकता विव्रीयमाणेन वाक्येन व्यापकता कुत्र उक्ता? प्राप्तौ। विवरण वाक्ये व्यापकता कुत्र उक्ता वर्तते? धर्मे। पूर्वोत्तर ग्रंथ विरोधः अस्ति न वा? इदानीम् अवगतम्? तर्हि किम् अयं ग्रंथ विरोधः? तर्हि उच्यते न, ग्रंथ विरोधः नास्ति। नागेशभट्टः कंचन विशेषं नियमं बोधयितुम् अस्मान् इच्छति। सः नियमः कः? तर्हि यदा संबंधयोः व्याप्य व्यापक भावः, संबंधयोः व्याप्य व्यापक भावे सिद्धे तेन संबंधेन तत्प्रतियोगिनः अपि व्याप्य व्यापक भावः सिद्ध्यति। पश्यन्तु, एकम् उदाहरणम् अहं वदामि। बह्निमान् धूमात् अत्र व्याप्यः कः वर्तते? व्यापकः कः अस्ति? बह्निः। एवं खलु? तर्हि बह्नि धूमयोर्मध्ये व्याप्य व्यापक भावः अस्ति न वा? अस्ति। धूम प्रतियोगिक संयोग संबंधः एवंच बह्नि प्रतियोगिक संयोग संबंधः अनयोर्मध्ये व्याप्य व्यापक भावः भवितुमर्हति न वा? यत्र यत्र धूम संयोगः वर्तते, संयोगः समवाय संबंधेन, यत्र यत्र धूम संयोगः वर्तते तत्र तत्र बह्नि संयोगः अस्ति न वा? यदि संयोगः, यदि इत्युक्ते संयोगः गुणस्वरूप एव, धूम संयोगः समवाय संबंधेन यत्र यत्र अस्ति तत्र तत्र समवाय संबंधेन बह्नि संयोगः अस्ति न वा? तर्हि समवाय संबंधेन धूम संयोगस्य बह्नि संयोगः व्यापकः भवति। भवति न वा? यत्र यत्र धूम संयोगः वर्तते, कुत्र? पर्वते, चत्वरे, गोष्ठे अस्ति, महानसे, तत्र तत्र बह्नि संयोगः अस्ति न वा? तर्हि इदानीं समवाय संबंधेन धूम संयोगस्य बह्नि संयोगः व्यापकः भवति। अत्र संबंधयोर्व्याप्य व्यापक भावः अस्ति न वा?
तर्हि संयोग संबंधेन संयोग संबंधिनोः प्रतियोगिनोरपि व्याप्य व्यापक भावः। संयोग संबंधेन धूमस्य संयोग संबंधेन बह्निः व्यापकः भवत्येव। अत्र स्वरूप संबंधे अनियोगिता संबंधेन अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अनियोगिता संबंधेन एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधस्य व्यापकः। एवं खलु अनियोगिता संबंधेन अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अनियोगिता संबंधेन व्यापकः। एवं खलु तर्हि तेन संबंधे यथा धूम संयोगस्य समवाय संबंधेन व्यापकः बह्निः संयोगः, तर्हि संयोग संबंधेन धूमस्य व्यापकः बह्निः भवति। अत्र अनियोगिता संबंधेन अजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधः अनियोगिता संबंधेन एजव्यवहित पूर्वत्व विशिष्टावरणत्व प्रतियोगिक स्वरूप संबंधस्य व्यापकः। तर्हि अनियोगिता संबंधेन संबंधयोः व्याप्य व्यापक भावः सिद्धः न वा? तर्हि अनियोगिता संबंधेन संबंधयोः व्याप्य व्यापक भावः सिद्धश्चेत् तेन संबंधेन प्रतियोगिनोः अपि व्याप्य व्यापक भावः सिद्धत्येव। अत्र स्वरूप संबंधस्य प्रतियोगी कः वर्तते? अवरणत्वम् एवञ्च एजव्यवहित पूर्वत्व विशिष्टावरणत्वम्। तर्हि स्वरूप संबंधेन अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् स्वरूप संबंधेन एजव्यवहित पूर्वत्व विशिष्टावरणत्वस्य व्यापकः भवत्येव। अवलोक्यता यत्र यत्र स्वरूप संबंधेन एजव्यवहित पूर्वत्व विशिष्टावरणत्वं वर्तते तत्र स्वरूप संबंधेन अजव्यवहित पूर्वत्व विशिष्टावरणत्वम् अस्ति न वा? अस्ति। अतः आदौ विव्रीयमाणेन वाक्येन संबंधस्य व्यापकत्वम् उक्त्वा संबंधस्य व्याप्य व्यापक भावे सिद्धे तत्संबंधस्य प्रतियोगिनोरपि तेनैव संबंधेन व्याप्य व्यापक भावः सिद्धः भवत्येव इति द्योतनाय विवरण वाक्ये धर्मयो व्याप्य व्यापक भावः उक्तः। इदानीं पूर्वोत्तर ग्रंथ विरोधः अतएव न वर्तते। संबंधस्य व्याप्य व्यापक भाव ग्रहे जाते सति तेन संबंधेन यस्य संबंध ययोर संबंधयोर मध्ये व्याप्य व्यापक भावः गृहीतः तस्य संबंधस्य यः प्रतियोगी तयोः प्रतियोगिनोरपि तेन संबंधेन व्याप्य व्यापक भावः भवति। अत्र पश्यन्तु अत्र एक्स प्रतियोगिक वाई संबंधः वर्तते, अत्र भी प्रतियोगिक टी संबंधः वर्तते। तर्हि वाई एक्स संबंधयोर मध्ये व्याप्य व्यापक भावे गृहीते अनेन संबंधेन अयं संबंधः वर्तते। अनेन संबंधेन अस्य प्रतियोगिनः एक्स एवञ्च अस्य प्रतियोगिनः वि अनयोर मध्येपि व्याप्य व्यापक भावः भवत्येव। अत्र पश्यन्तु धूम संयोग बह्नि संयोग धूम प्रतियोगिक संयोग संबंधस्य बह्नि प्रतियोगिक संयोग संबंधः व्यापकः भवति।
भवति न वा? तर्हि अत्र सम्बन्धयोर्मध्ये व्याप्य व्यापक भावे गृहीते सम्बन्धस्य प्रतियोगिनोर्मध्ये धूमवह्न्योर्मध्येपि अनेन संबंधेन अर्थात संयोग संबंधेन व्याप्य व्यापक भावः भवत्येव। प्रकृतस्थले अस्माकं अपवाद पदार्थ प्रसंगे उद्देश्यतावच्छेदक संबंध रूप प्राप्त्योर्मध्ये व्याप्य व्यापक भावे गृहीते उद्देश्यतावच्छेदक प्रतियोगिक संबंधयोर्मध्ये व्याप्य व्यापक भावः गृहीतः। तर्हि तेन संबंधेन अर्थात उद्देश्यतावच्छेदकं येन संबंधेन तिष्ठति सह संबंधः उद्देश्यतावच्छेदकतावच्छेदक संबंधः कथ्यते। तर्हि उद्देश्यतावच्छेदक प्रतियोगिक संबंधयोर्मध्ये व्याप्य व्यापक भावे गृहीते उद्देश्यतावच्छेदकतावच्छेदक संबंधेन प्रतियोगिनोरपि व्याप्य व्यापक भावः भवति। अवगतम्? किम किम? उद्देश्यतावच्छेदकं येन संबंधेन तिष्ठति सह संबंधः उद्देश्यतावच्छेदकतावच्छेदक संबंधः कथ्यते। साध्यम येन संबंधेन तिष्ठति सह संबंधः साध्यतावच्छेदक संबंधः। प्रतियोगी येन संबंधेन तिष्ठति तर्हि उद्देश्यतावच्छेदकं येन संबंधेन तिष्ठति सह संबंधः उद्देश्यतावच्छेदकतावच्छेदक संबंधः। तर्हि इदानीम् उद्देश्यतावच्छेदक प्रतियोगिक संबंधयोर्मध्ये व्याप्य व्यापक भावः गृहीतः चेत् उद्देश्यतावच्छेदकतावच्छेदक संबंधेन उद्देश्यतावच्छेदक धर्मयोरपि व्याप्य व्यापक भावः नूनं भवत्येव। दण्डापूपिक न्यायेन। अत्र कश्चन क्लेशः? कोई दिक्कत है? अतः विव्रण विव्रीयमाण ग्रंथयोः विरोधः नास्ति। अवगतम्? प्रायः अयं विषयः एतदर्थं बोधितः यत् टीका ग्रंथेषु न वर्तते और आपके विशेष बुद्धि के लिए ऐसा आप चिंतन करें, इसलिए ये ना प्राप्ति इसका अर्थ वर्णन करके इधर धर्म में व्यापकत्व बोधित है, उधर प्राप्ति में व्यापकत्व बोधित है, इसको बता करके ये मूलतः स्थूल दृष्टिया विरोध लग रहा है, लेकिन विरोध नहीं है, क्योंकि हम लोग बन्ही धूम के बीच में व्याप्य व्यापक भाव है ऐसा तो जानते ही। कभी ये नहीं चिंतन किए कि धूम संयोग का बन्ही संयोग भी व्यापक होता है। नैयायिक लोग तो जानते ही हैं, हम वैयाकरण लोग ऐसा चिंतन नहीं करते। तो ये चिंतन भी आप वैयाकरण लोग करो, इसको बताने के लिए। जब ऐसा संबंधों में व्याप्य व्यापक भाव होगा तो संबंध का जो प्रतियोगी है उनके बीच भी उसी संबंध से, दूसरे किसी संबंध से नहीं, उसी संबंध से व्याप्य व्यापक भावः भवत्येव। तेनैव संबंधेन संबंध प्रतियोगिनोरपि व्याप्य व्यापक भावः भवत्येव इति द्योतनाय येन न प्राप्ते यो विधि आरभ्यते स तस्य बाधको भवति। एतदनन्तरं विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्तिर्यः सामान्य धर्मः तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधः। क्या आवश्यकता पड़ गई थी नागेश भट्ट जी को ऐसा व्याख्या और परिभाषा का निरूपण करते हैं तो ऐसा तो उसका स्वयं से लंबा चौड़ा परिष्कार नहीं करते हैं ना। असिद्धम बहिरंगम अंतरंगे अत्र अंतरंगस्य सामान्य लक्षणम् उक्तम् बहिरंगस्य सामान्य लक्षणम् उक्तम्। यदि कश्चन परिष्कारः अपेक्षितश्चेत् टीकाकृद्भिः परिष्कारः उच्यते। मूल ग्रंथे तो बहुत्र तथा परिष्कारः न भवति खलु।
और वो परिष्कार करने लगे, परिष्कार किए भी तो उसको देख करके लग गया विरोध है भाई। तर्हि ग्रंथकारः किं प्रदर्शयितुम् इच्छति, अस्मान् किं ज्ञापयितुम् इच्छति, अमुमेव नियमं ग्रंथकारः ज्ञापयितुम् इच्छति। तस्मात् अत्र विशेष यत्नः कृतः। अन्यथा यत् कर्तृकावश्य प्राप्तौ इत्यनन्तरं येन इत्यत्र कर्तरि तृतीया प्राप्तम् इत्यत्र भाव नपुंसके भावे अक्तः इति सूत्रेण अक्त प्रत्ययः। तथा च यच्छास्त्र कर्तृकावश्य प्राप्तौ यो विधि आरभ्यते सतस्य बाधको भवति तस्य परिष्कृतं स्वरूपं वयं ज्ञात्वा यथा पूर्वम् अस्माभिः समन्वयः कृतः तद्रीत्या समन्वयः कर्तुं शक्यते। तर्हि तदनन्तरं पुनः उद्देश्यतावच्छेदक धर्मयोः व्याप्य व्यापक भावः अस्ति इति बोधनाय विव्रियमाणस्य वाक्यस्य विवरणं वाक्यं प्रदत्तम्। इदानीं विवरण समानार्थकत्वं विव्रियमाणस्य अपेक्षते। विव्रियमाणे तु प्राप्तौ आवश्यकत्वम् उक्तं भवति, विवरणे तु धर्मे व्यापकत्वम् उक्तं भवति इति कृत्वा विरोधः, तस्य विरोधस्य एवं रीत्या परिहारः करणीयः। अवगतं? चलन्तु अग्रे। आया ना, कोई दिक्कत नहीं है ना? हाँ, तर्हि अग्रे चलन्तु। इदानीं कठिन हो रहा है क्या? वो अपवाद पदार्थ थोड़ा ऐसा है ही, उसको ठीक से यदि न बताया जाए तो ठीक नहीं होगा, मुझे भी संतुष्टि नहीं होगी, इसलिए पूरा पूरा समझ करके चलने से ठीक है। इदानीं नयर्थद्वयेन प्राप्त पदार्थ प्राप्तौ आवश्यकत्वम् उक्तं भवति इति उक्त्वा येन न प्राप्ति इत्यस्य अर्थः कृतः यत् कर्तृकावश्य प्राप्तौ, आवश्यं प्राप्तौ इति तु नोक्तम्। अत्र प्रश्नः लुम्पेत् आवश्यमः कृत्ये इति इष्टि वर्तते, इत्युक्ते कारिका प्रदर्शिता वर्तते। लुम्पेत् आवश्यमः कृत्ये तुंकार मनसोरपि तस्य एक देशांशः वर्तते। लुम्पेत् आवश्यमः कृत्ये अर्थात कृत्य प्रत्ययान्त तदादौ परतः आवश्यम शब्दावयवस्य मकारस्य लोपः भवति। तस्य उदाहरणम् आवश्य लाभ्यम, आवश्य पाभ्यम। लुई लवने पुई पवने धातुः वर्तते। अस्मात् धातोः ओरावश्यके उवर्णान्तात् धातोः आवश्यके अर्थे द्योत्ये उपपदेन प्रत्यय विशेषणम् एतदस्ति इति भाष्ये सिद्धान्तितम्। आवश्यम शब्दावयवस्य मकारस्य लोपने और आवश्यके उवर्णान्तात् धातोः आवश्ये अर्थे द्योत्ये धातोः ण्यत् प्रत्ययः भवति। तर्हि आवश्यम लुई इति उवर्णान्त धातुः वर्तते। अस्मात् धातोः ण्यत् प्रत्ययः लू ण्यत् णकारस्य तकारस्य इत्संज्ञा अचोणिति इत्यनेन वृद्धि आवादेशे लाभ्य सुप्रत्यय अनादेशे लाभ्यम। आवश्यम
लाभ्यम इति स्थितिः वर्तते। अत्र लाभ्य इति कृत्य प्रत्ययान्त तदादि अस्ति न वा? तस्मिन् परतः आवश्यं शब्दावयवस्य मकारस्य लोपः भवति, तदा आवश्य लाभ्यम आवश्य पाभ्यम इति रूपं भवति। यदा यत् प्रत्ययः क्रियते अथवा कृत्याः इति एकं सूत्रं वर्तते। कृत्याः अनेन सूत्रेण कुत्वं निषिध्यते। ण्यति प्रत्यये परतः आवश्यपाच्यम् आवश्यरोच्यम्। अत्रापि आवश्यं पाच्य इति स्थिते लुम्पेत् आवश्यमः कृत्ये इति अंशेन कृत्य प्रत्ययान्त तदादौ परतः मकारस्य लोपः तेन आवश्य पाच्यम् आवश्य रेच्यम् इति रूपं भवति। यदि आवश्यः अर्थात् द्योत्यो न भवति तदा पाक्यं वाक्यं रोक्यम् इति रूपं भवति इति सिद्धान्तकौमुद्याम् उदाहरणं दत्तम्। यत्र कृत्य प्रत्ययान्त तदादि न भवति तत्र मकार लोपः न भवति। यथा आवश्यकाधमर्ण्ययोः ऋणिनि आवश्यंकारी आवश्यंकारी शतं दायी शतं दायी तु इत्यत्र प्राप्ति एव नास्ति। आवश्यंकारी अत्र ऋणी प्रत्ययः वर्तते। स ऋणी प्रत्ययः कृत्य संज्ञकः नास्ति, अतः आवश्यं घटकमकारस्य लोपः न भवति। अत्र यच्छास्त्र कर्तृकावश्य प्राप्तौ प्राप्तौ इत्यत्र यच्छास्त्र कर्तृकावत् आवश्य प्राप्तौ अत्र प्राप्ति इत्यत्र क्तिन् प्रत्ययः वर्तते। सः क्तिन् प्रत्ययः कृत्य संज्ञकः नास्ति। तर्हि कृत्य संज्ञक प्रत्ययान्त तदादि परकत्वाभावेन आवश्यं घटकस्य मकारस्य लोपः न स्यात्। तथा सति यत्कर्तृकावश्य प्राप्तौ यो विधिः आरभ्यते इति आवश्य प्राप्तौ इति शब्द स्वरूपमेव असाधु स्यात्। यथा आवश्यंकारी इत्यत्र मकार लोपः न भवति तद्वत् आवश्य प्राप्ति इत्यत्रापि मकार लोपेन न भाव्यम् अपितु आवश्यं प्राप्तिः प्राप्तौ यो विधि आरभ्यते। एवं कृत्वा रूपं स्यात् इति प्रश्नः। तस्य समाधानार्थम् उच्यते यथा आवश्यम् अयं शब्दः वर्तते तत्समानार्थकः आवश्य शब्दोऽपि अस्ति। आवश्यं शब्द समानार्थकः आवश्य शब्दोऽपि वर्तते। एवंच यदा आवश्यं शब्दः अस्ति अव्ययं वर्तते आवश्यम् इति तदा आवश्यंकारी इत्यत्र कारी इति कृदन्त तदादि वर्तते। तस्मिन् योगे षष्ठी प्राप्ता तस्याः षष्ठ्याः अपवादभूतं सूत्रं वर्तते अकेनोर भविष्यदाधमरण्ययोः षष्ठीं प्रबाध्य द्वितीया भवति। आवश्यम् इत्यव्ययात् उत्पन्नायाः द्वितीयायाः लोपः। तर्हि तदानीमपि आवश्यंकारी इति रूपं सिद्ध्यति। यदि आवश्यं शब्द समानार्थकः आवश्य शब्दः वर्तते तथा सति षष्ठी प्राप्ता आवश्य शब्दात्
षष्ठीं प्रबाध्य इन्नंत तदादि योगे अकेनोर भविष्यदाधमरण्ययोः इति सूत्रेण द्वितीया विभक्तौ आवश्यम कारी इति रूपम स्यत्येव। अतः आवश्यम शब्द समानार्थकः आवश्य शब्दोपि अस्ति इति भूतिकाराणाम् आशयः। इदानीं कश्चन विचारः अस्ति यत् तद्विषये एव वदामि। विचारः वर्तते यत् आवश्यं शब्दः अपि अस्ति एवञ्च तत्समानार्थकः आवश्य शब्दः अपि अस्ति इति उक्तं खलु। आवश्यं शब्द समानार्थकः आवश्य शब्दः वर्तते, तत्र प्रमाणम् आवश्यकाधमरण्ययोः ऋणि इति सूत्र घटक आवश्यक इति निर्देश एव वर्तते। निर्देशः कथम् आवश्यं शब्द समानार्थकः आवश्य शब्दः वर्तते इति इत्यत्र आवश्यकाधमरण्ययोः इति सूत्र घटक आवश्यक शब्दः कथं प्रमाणं भवति इति चेत् आवश्य शब्दात् भावः इत्यर्थे आवश्यम भावः आवश्यकः मनोज्ञादित्वात् बुई प्रत्ययः। बु इत्यस्य स्थाने अकादेशे एवञ्च आदौ वृद्धौ आवश्यक इति रूपं भवति। आवश्यं शब्दः वर्तते, तत्समानार्थकः आवश्य शब्दोपि स्वीकार्यः। किमर्थम् इति प्रश्नः। यतोहि केवलम् आवश्यम् एक एव शब्दस्य तथा सति आवश्यंकारी आवश्य लाभ्यम् आवश्य पाभ्यम् इत्यादि प्रयोगानां सिद्धिः भविष्यति मकारलोपे कृते। तर्हि आवश्यं शब्द समानार्थकः आवश्य शब्दोऽपि अस्ति इति कथनस्य किम् औचित्यम्? तर्हि उच्यते मकारलोपः केन कर्तव्यः? लुम्पेद आवश्यमः कृत्ये अनेन मकारलोपः एवं खलु। मैंने बड़ा ग्रंथ को इधर उधर पलटा और सोचा कि आप लोगों को रिफरेंस बताऊं कि ये सही में ये है कहां। मुझे तो नहीं मिला। काशिका में मिला, कैयट में मिला, लेकिन किसी सूत्र के रूप में, वार्तिक के रूप में, भाष्य वचन के रूप में ये कहां है वो मिला नहीं। काशिका कारेण उच्यते यत् मयूर व्यंसकादयश्च इति उच्यते इति उक्तं न वर्तते। काशिका कारस्य तात्पर्यं वर्णयता न्यासकारेण उक्तं यत् मयूर व्यंसकादिगणे अनेकानि सूत्राणि गणसूत्राणि वार्तिकानि च पठितानि वर्तन्ते। आख्यातम आख्यातेन क्रिया सातत्ये अन्य पदार्थे बहूनि सूत्राणि पठितानि वर्तन्ते। मयूर व्यंसकादिगणः आकृतिगणः तत्रैव आवश्य लाभ्यम् इत्यादि शब्दानां पाठं कृत्वा तत्र मकार लोप सिद्ध्यर्थम् लुम्पेदावश्यमः कृत्ये इति वार्तिकम् अथवा कारिकायाः एकदेशांशः पठनीयः इति कंठरवेन नोक्तं वर्तते। न्यासकारस्य तात्पर्यं केवलम् आवश्य लाभ्यम् इत्यादयः मयूर व्यंसकादि गणे पठिताः एतावदेव उक्तमस्ति। मयूर व्यंसकादि गणे पठिताः इत्यनेन मयूर व्यंसकादयश्च इत्यनेन समासः भवति।
समासे जातेपि अयं मकारः सुपः अवयवः न भवति इति कृत्वा सुपो धातु प्रातिपदिकयोः इति सूत्रेण लोपः न स्यात्। तदर्थं लुम्पेद आवश्यमः कृत्ये इत्यनेन लोप विधानार्थं मयूरव्यंसकादिगणे अयं कारिकांशः पठनीयः। मयूरव्यंसकादिगणः आकृतिगणो वर्तते इति तस्य आशयः। इदानीं ये एवं लिखन्ति आवश्यम शब्द समानार्थकः आवश्य शब्दोऽपि वर्तते, तेषां नये लुम्पेद आवश्यमः कृत्ये अयम् अंशः मयूरव्यंसकादिगणे न पठनीयः। कुतः? इदानीं आवश्यम लाभ्यम इत्युक्ते इदानीम् आवश्य शब्दात् क्रिया विशेषणत्वात् द्वितीया विभक्तिं कृत्वा आवश्यम लाभ्यम मयूरव्यंसकादित्वात् समासे कृते सुपो धातु प्रातिपदिकयोः इति सूत्रेण अमः लुक् भविष्यति। तथा सति आवश्य लाभ्यम इति रूपम् एनम् अंशं विनापि लुम्पेद आवश्यमः कृत्ये इति अंशं विनापि इदं रूपं साधयितुं शक्यते। तर्हि एतद् रूप साधनाय इदं वार्तिकम् अथवा वार्तिकांशः अथवा कारिकांशः न स्वीकरणीयः। अतएव न क्वचित् वार्तिक रूपेण न क्वचित् भाष्य रूपेण न वा सूत्र रूपेण एतादृशं वचनम् उपलभ्यते। अतः कैयटाचार्येण न्यासकारेण वा किमपि रिफरेन्स् न दत्तम् यत् अत्र इदं वाक्यम् उक्तं वर्तते। केवलं लुम्पेद आवश्यमः कृत्ये इत्यनेन मलोपः, किन्तु इदं कुत्र अस्ति? सूत्रेण वर्तते, वार्तिक रूपेण इदं वचनं नोपलभ्यते। भाष्ये मूले कैयटे तु अस्ति। महोदय साकमपि सायंकाले मया चर्चा कृता, तैः अपि एवमेव उक्तम्। रिफरेन्स् इत्युक्ते मूल पंक्तिः कुत्रत्या इति न ज्ञायते, केवलं व्याख्या ग्रन्थेषु इयं पंक्तिः हिता। तस्मात् प्रामाणिकत्वम् अस्य वचनस्य नास्ति। यतोहि यदर्थम् इदं वचनं स्वीकर्तव्यम् आवश्यमः मकारलोपार्थं, तर्हि आवश्यम शब्द समानार्थकः यदि आवश्य शब्दः स्वीक्रियते तदा मकारलोपस्य आवश्यकता न एव नास्ति। क्लिप्तं यत् सूत्रं वर्तते सुपो धातु प्रातिपदिकयोः तेनैव सूत्रेण क्रियाविशेषणत्वात् द्वितीयायाः उत्पन्नायाः द्वितीयायाः आवश्य लभ्यम् इत्यादौ सुपो समासे कृते सुपो धातु प्रातिपदिकयोः सूत्रेण लुक् भविष्यति। तदर्थं वचनमिदं नावश्यकम्। अतः अस्य वचनस्य अप्रामाणिकत्वे आवश्यम शब्द समानार्थकः आवश्य शब्दः अपि स्वीकरणीयः। तत्र च प्रमाणं भवति आवश्यकाधमरण्ययोः ऋणिनि इति सूत्र घटक आवश्यक इति निर्देशः। यह निर्देश भी कैसे प्रमाण है, बड़ी देर में मुझे समझ में आया। यदि आवश्यम शब्द समानार्थकः आवश्य शब्दः न स्यात् तर्हि बुइ प्रत्ययः कस्मात् शब्दात् आवश्यम इति मान्तात् आवश्यम शब्दात् बुइ प्रत्ययः करणीयः। आवश्यम भावः। इदानीं बुइ प्रत्यय कृते अकादेशे कृते आवश्यम अक आवश्यमक इति रूपं स्यात्, आवश्यक इति रूपं न स्यात्। तथा सति आवश्यकाधमरणयोः इति सूत्र घटक आवश्यक इति निर्देशः असंगतः स्यात्। यदि आवश्यम शब्द समानार्थकः आवश्य शब्दः स्वीक्रियते तर्हि मनोज्ञादित्वात् बुइ प्रत्ययः आवश्य शब्दात् भविष्यति। बुइ प्रत्यय कृते अकादेशे आदिवृद्धौ आवश्य अक पररूपे आवश्यक इति रूपं सिद्धम्। इदानीं
आवश्यकाधमरण्ययोः इति सूत्रे भगवता पाणिनिना निर्दिष्टस्य आवश्यक शब्दस्य साधुत्वं वक्तुं शक्यते। अतः आवश्यम शब्द समानार्थक आवश्य शब्दः अपि अस्ति इत्यत्र प्रमाणं वर्तते आवश्यकाधमरण्ययोः इति सूत्र घटक आवश्यक इति निर्देशः। कैसे प्रमाण है मित्र, नहीं समझे? निर्देशः इदानीं तत्समानार्थकः अपरस्य शब्दस्य स्वीकारे प्रयोजनमपि अस्ति। किं प्रयोजनं? लुम्प्येद आवश्यमः कृत्ये अधः वार्तिकं न स्वीकरणीयं भवति। वार्तिकम् अस्ति अथवा कारिकायाः एकदेशः अस्ति, मम सम्यक्तया ज्ञातं न वर्तते। अतः भवन्तः यदि अन्विषन्ति चेत् मामपि ज्ञापयन्तु। यावत्पर्यन्तं रात्रौ 2 वादनपर्यन्तम् अहं दृष्टवान्, न क्वचित् लब्धवान्। और आवश्यके कृत्याः आवश्यकाधमरण्ययोः ऋणी ऋण आवश्यके एतेषां सूत्राणां सिद्धांत कौमुदी, काशिका, न्यास, भाष्य, प्रदीप, कैयट, उद्योत यावन्ति व्याख्यानानि वर्तन्ते तानि सर्वाण्यपि दृष्टानि। एकत्र ऐप अस्ति खलु, तत्र 6.1 षष्ठाध्यायस्य प्रथमपादस्य 149 सूत्रे इदं लिखितम् अस्ति काशिकायाम् इति रिफरेन्स् दत्तम्। तत् सूत्रम् उद्घाटितं चेत् तत्र किमपि नास्ति। आप देख सकते हैं न्यास में ये रेफरेंस लिख करके वहां डला है 6.1.149। इसके काशिका में यह वचन उपलब्ध होता है, लेकिन उसकी काशिका खोलिए तो वहां वो वचन ही नहीं। अतः इदं वचनं प्रामाणिकं न वर्तते, अतएव वार्तिकृता न उल्लिखितम्। 6.1.149 षष्ठाध्यायस्य प्रथमपादस्य 49 शतसंख्याकं सूत्रं वर्तते। हाँ, तत्र अस्ति काशिकायां नहीं। अणिया आवश्यके, एक लोग अणिया आवश्यके, दूसरे लोग और आवश्यके, ये दोनों सूत्र का न्यास खोलिए। अणिया आवश्यके, दूसरे लोग और आवश्यके, तीसरे लोग कृत्याः कृत्याश्च। एक अणिया आवश्यके बोला, दूसरे लोग और आवश्यके, तीसरे लोग कृत्याश्च। हाँ, उसके न्यास में देखिए तो न्यास में ये संख्या दिया हुआ है इसका 614। न्यास नहीं मिला? हाँ हाँ, वहां है कुछ। क्या न तत्तु अस्ति। केवलम अत्र न्यास ग्रंथे पठन्तु। अत्र मयूर व्यंसकादि आप में कृत्याः ये मिला आप कौन सूत्र? हाँ, न्यास न्यास
कुत्र न अणीय अणीय आवश्यके और आवश्यके तत्र अस्ति हाँ मयूरव्यंसकादेः आकृतिगणत्वात् अवश्यलाभ्य प्रभृत लाभ्य प्रभृतयस्तत्र द्रष्टव्याः इति दर्शयति। इत्युक्ते आवश्य लाभ्यम इत्यस्य शब्दस्य मयूरव्यंसकादि गणे पाठः करणीयः अयम् आशयः अस्ति। आपने क्यों कौन निकाला है? कृत्याश्च आपने कौन? हाँ आवश्यकाध्यमरण्ययोः ऋणी ये सूत्र निकालिए। आवश्यकाध्यमरणयोः ऋणीय आवश्यके इति न निष्कासितम्। ऋणीय इति तु अत्र काशिका अस्ति खलु। अत्र रेफरेन्स् दत्तम् अस्ति 161149 अत्र पश्यन्तु काशिकायाम् अस्ति। इसको फोटो खींच के रख लीजिए। हाँ फोटो खींच के रख लीजिए। उसमें देखिए उसके काशिका में वो है 61149। देखिए उसके काशिका में है नहीं है नहीं है। वचन तो उपलब्ध होता है लेकिन ये मूल कहां का है? वो जो रेफरेंस दिया है मित्र उसको वहां दिया है, वहां खोजने से नहीं मिलता। उत्तम जी देखिए। हाँ तो जोर से बोलिए, ऐसे डर क्यों रहे हैं? नहीं मिला। ये लिखा है रेफरेंस काशिका 6.1.149। इसके काशिका में जाइए। नहीं है। अतएव टीकाकृत भी तथा व्याख्यातम सह ग्रंथः तथा यथा मया स्वबुद्ध्या निवेदितम तद्वत् सह ग्रंथः योजनीयः। तर्हि लुम्पेद आवश्यमः कृत्ये इत्यस्य अप्राप्तौ कथं मकारलोपः? तर्हि तस्य समाधानं वर्तते आवश्यम शब्द समानार्थकः आवश्य शब्दोपि वर्तते। अतः अत्र मकारलोपस्य आवश्यकता नास्ति। आवश्यम शब्द समानार्थकः आवश्य शब्दः अस्ति तत्र प्रमाणम् आवश्यकाधमरण्ययोः ऋणिः इति सूत्र घटक आवश्य इति निर्देशः। वो कैसे प्रमाण है ये बुद्धि में रखना। अग्रे हाँ अग्रे हाँ हाँ एवं तुंकारमनसोरपि एवं खलु। एवं किंतु कुत्र पुत्रत्यम इदं वचनम वार्तिक रूपेण वर्तते अथवा एकत्र इष्टिया अनया इष्टिया इति लिखितम्। इष्टि इत्युक्ते भाष्यकारस्य एव इष्टिः भवति खलु। तर्हि भाष्ये कुत्र इयम् इष्टिः? यथा द्विपर्यन्तानामेव इष्टिः, द्विपर्यन्तानामेव इयम् इष्टिः भाष्ये उपलभ्यते। तद्वत् यदि लुम्पेद आवश्यमः कृत्ये तुंकारमनसोरपि यदि इष्टिः अस्ति चेत् इयम् इष्टिः भाष्ये कुत्र अस्ति इति अन्वेषणीयं खलु।
किम किम हाँ एवं तर्हि पूर्वाचार्याणां वर्तते पूर्वाचार्याणाम् अस्ति इदानीं तु भगवता पाणिनिना कात्यायनेन पाणिनीय व्याकरणे इत्युक्ते ऋषित्रयस्य वचनमेव अस्माभिः प्रमाणत्वेन अंगीक्रियते ऋषित्रयस्य वचनं यदि न भवति चेत् पाणिनीय सूत्रेषु अथवा पाणिनीय व्याकरणेषु अंतर्भावः न भवति खलु चांद्र व्याकरणस्य हैम व्याकरणस्य यानि सूत्राणि वर्तन्ते तानि सूत्राणि पाणिनीय व्याकरणे न अंतर्भवन्ति तस्मात् इदानीं वचनं तु अस्ति वचनं नास्ति इति अहं न वदामि किन्तु इदं वचनं सूत्रकारेण न सूत्ररूपेण पठितं वार्तिककारेण वा वार्तिकरूपेण पठितं नास्ति भाष्यकारेण कस्मिंश्चित् सूत्रे वचनरूपेण न पठितं तर्हि किं मुनित्रयातिरिक्तस्य पाणिनीयाः प्रमाणत्वेन वचनं मुनित्रयातिरिक्तं वचनं पाणिनीयाः प्रमाणत्वेन न स्वीकुर्वन्ति एवं इदानीं पूरा संपूर्णा कारिका अस्ति आवश्यमः लुम्पेद आवश्यमः कृत्ये तुंकार मनसोरपि किम किम हाँ एवं एवं तद् अवश्यमः कृत्ये लोपो वक्तव्यः उदाहरणम् अवश्य भाव्यम् इदानीम् आवश्य भाव्यम् इत्यत्र कृत् प्रत्ययः वर्तते यदि आवश्यम शब्द समानार्थकः अवश्य शब्दः स्वीक्रियते चेत् यथा अवश्य लाभ्यम् इत्यस्य सिद्धि तद्वत् अवश्य भाव्यम् इत्यस्यापि सिद्धिः भवितुमर्हति किंच आवश्यक शब्दस्य यदि मान्तमेव आवश्यम् इति शब्दस्य तर्हि आवश्यक इति शब्दस्य सिद्धिः न स्यात् खलु मान्तादेव भूयि प्रत्ययः अङ्गीकर्तव्यः तत्र मकार भूयि प्रत्ययस्तु कृत्य संज्ञकः नास्ति तर्हि इदानीं भूयि प्रत्यये परतः मकारस्य लोपः न स्यात् तर्हि आवश्यक इति निर्देशः कथम् अतः आवश्यम शब्द समानार्थकः अवश्य शब्दः अंगीकार्यः अंगीक्रियते चेत् इदानीं तेनैव सर्वेषां निर्वाहः भवति चेत् इदं वचनं किमर्थम् अंगीकरणीयम् वचनम् अस्ति वचने इदं वचनम् एव नास्ति इति तु अहं न वदामि बहुत्र टीकाग्रन्थेषु इदं वचनं प्राप्तम् अतः वचनं वर्तते किन्तु वचनं किमर्थम् अंगीकरणीयम् न वचनं किमर्थम् अंगीकरणीयम् मलोपार्थम् मलोपं कृत्वा किम् आवश्य भाव्यम् आवश्य लाभ्यम् आवश्य पाव्यम् इत्यादि प्रयोगानां सिद्ध्यर्थं खलु एताद् दृशानां प्रयोगानां सिद्ध्यर्थं मलोप विधानार्थं यदि इदं वचनम् अपि स्वीक्रियते तदापि आवश्यं भावः इत्यर्थे यदि मनोज्ञादित्वात् आवश्यम् इत्यस्मात् मान्तात् शब्दात् भूयि प्रत्ययः अंगीक्रियते चेत् आवश्यकः शब्दः भवितुं नार्हति एवं खलु तस्मात् आवश्यक आवश्यम शब्द समानार्थकः आवश्य शब्दः अपि स्वीकरणीयः भूति टीकायामपि एवमेव व्याख्यातं वर्तते जयदेव मिश्राणां विजया टीका अस्ति तस्यां टीकायामपि आवश्यम शब्द समानार्थकः आवश्य शब्दोपि अस्ति इति विजया टीकायामपि अस्ति एवञ्च दाक्षिणात्यानां प्रामाणिकी या टीका वर्तते तत्रापि एवमेव व्याख्यातम् अस्ति इत्युक्ते एतेषाम् आचार्याणाम् अभिप्रायः वर्तते यत् आवश्यं शब्द समानार्थकः आवश्य शब्दोपि अस्ति तत्र प्रमाणं वर्तते आवश्यकाधमरण्ययोः ऋणि इति सूत्रघटक आवश्य इति निर्देशः अर्थात्
यावत् पर्यन्तम आवश्यम शब्द समानार्थकः आवश्य शब्दः न अंगीक्रियते तावत् आवश्यक इति निर्देशस्य संगतिः न भवति। कथं न भवति इति तस्य विवरणं मया प्रस्तुतं। मान्तात् यदि भूयि प्रत्ययः क्रियते तर्हि भूयि प्रत्यये परतः केनचित् सूत्रेण मकारलोपः न प्राप्तः। किं किं द्वितीया भविष्यति खलु अकेनेर भविष्यदाधमरण्ययोः इन अस्ति खलु। इन इत्युक्ते णिनि प्रत्ययः तर्हि कारी इति इन्नन्त तदादि वर्तते तद् योगे षष्ठीं बाधित्वा द्वितीया भविष्यति आवश्यं कारी। तर्हि इदानीं शब्दस्वरूपस्य साधुत्वमपि जातम् यत् कर्तृकावश्य प्राप्तो यो विधि आरभ्यते इत्यस्य विवरणमपि जातम्। इदानीं विवरणवाक्ये सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्वम् इति विशेषणं दत्तं वर्तते। अस्ति न वा? विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्ति यह सामान्य धर्म तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य। तर्हि सामान्य धर्मे किं विशेषणमस्ति? विशेष धर्मावच्छिन्न वृत्तित्वं सामान्य धर्मे विशेषणं वर्तते। अत्र प्रश्नः सामान्य धर्मः इत्युक्ते व्यापक धर्मः। व्यापक धर्मे व्याप्य धर्मावच्छिन्न वृत्तित्वं विशेषणं दत्तमस्ति। घटत्वं द्रव्यत्वम् अनयोर मध्ये व्यापक धर्मः कः भवति? द्रव्यत्वम्। व्याप्य धर्मः कः अस्ति? यदि घटत्वावच्छिन्ने अर्थात घटत्वाधिकरणे घटे द्रव्यत्वं वृत्ति न स्यात् तर्हि तस्य व्यापकत्वमेव भज्येत। व्यापकत्वं नाम तदवन्निष्ठात्यन्ताभावात् प्रतियोगित्वं व्यापकत्वं। व्यापकत्वं नाम तत्पदेन व्याप्यत्वेन अभिमतः पदार्थः तच्छब्देन ग्राह्यः। एवञ्च अत्र घटत्वं व्याप्यत्वेन अभिमतं वर्तते। तद्वत् इत्युक्ते घटत्ववान् घटः तन्निष्ठायाः अत्यन्ताभावः इत्युक्ते द्रव्यत्वं नास्ति। इत्याकारक प्रतीति साक्षिकः द्रव्यत्वात्यन्ताभावः धर्तुं न शक्यते यतो हि द्रव्यत्वम् अस्ति अपितु पटत्वं नास्ति मठत्वं नास्ति इति अत्यन्ताभावः। तत्प्रतियोगित्वं पटत्वे मठत्वे अप्रतियोगित्वं द्रव्यत्वे इति कृत्वा घटत्वस्य द्रव्यत्वं व्यापकं भवति। यदि घट व्याप्य धर्मावच्छिन्ने घटत्वावच्छिन्ने द्रव्यत्वं वृत्ति न स्यात् तर्हि तस्य व्यापकत्वमेव भज्येत। व्यापकत्वं भज्येत इत्यस्य आशयः घटत्वाधिकरणे घटे यदि द्रव्यत्वं नास्ति तर्हि द्रव्यत्वात्यन्ताभावः अपि लभ्येत। तर्हि घटत्वाधिकरणे घटे द्रव्यत्वं नास्ति इति प्रतीति साक्षिक द्रव्यत्वात्यन्ताभाव प्रतियोगित्वमेव द्रव्यत्वे स्यात् अप्रतियोगित्वं न स्यात् तथा च तस्य व्यापकत्वमेव नास्ति भज्येत। अतः यदि द्रव्यत्वं घटत्वस्य व्यापक धर्मः वर्तते तर्हि व्यापक शब्द प्रयोगेनैव व्याप्य धर्मावच्छिन्नाधिकरण वृत्तित्वं व्यापक धर्मस्य लभ्यते एव। इंक्लूड अस्ति। अतः सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्व विशेषणं किमर्थं दत्तम इति प्रश्नः। प्रश्नः न अवगत? चिंता मत कीजिए, फिर मैं कहूंगा, प्रसन्न होकर कहिए कि फिर कहिए। मुझे भी मैंने बहुत उत्साह से मैं कहता हूं ना, एकदम से आप बिना प्रसन्न के कह देंगे कि नहीं आया तो इसलिए इदानीं सामान्य धर्मे इत्युक्ते
व्यापक धर्मे, पंक्ति ही दृश्यता ग्रंथ की मूलेपि अस्ति। विशेष शास्त्रोद्देश्य विशेष धर्मावच्छिन्न वृत्ति सामान्य धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधा। तर्हि सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्वं विशेषणतया दत्तम् अस्ति न वा? विशेष धर्मावच्छिन्न वृत्ति यह सामान्य धर्म कर्मधारय तद्धर्मावच्छिन्नोद्देश्यताक शास्त्रस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधा। तर्हि विशेष धर्मावच्छिन्न वृत्ति इत्यस्य सामान्य धर्मेण साकं कः समासः अस्ति? कर्मधारय। कः समासः? कर्मधारय। समासं कृत्वा अत्र न वदामि, भवन्तः व्युत्पन्नाः अतः समासं जानन्ति। तर्हि विशेष धर्मावच्छिन्न वृत्तिः यः सामान्य धर्मः, विशेष धर्मावच्छिन्न वृत्तिश्च सामान्य धर्मश्च इति विशेष धर्मावच्छिन्न वृत्ति सामान्य धर्म तेन धर्मेण अवच्छिन्ना उद्देश्यता यस्य शास्त्रस्य तच्छास्त्रं विशेष धर्मावच्छिन्न वृत्ति सामान्य धर्मावच्छिन्नोद्देश्यताक शास्त्रं तस्य विशेष धर्मावच्छिन्नोद्देश्यताक शास्त्रेण बाधा। तर्हि सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्व विशेषणं दत्तमस्ति न वा मूले नागेशभट्टेन? तर्हि इदं विशेषणं किमर्थं? यतोहि सामान्य धर्मः इत्युक्ते व्यापक धर्मः। तर्हि व्यापक धर्म कथनेनैव व्याप्य धर्मावच्छिन्न वृत्तित्वं व्यापक धर्मस्य लभ्यते। शब्द प्रयोग महिम्नैव वह्नि व्यापकः इत्युक्ते धूमाधिकरण वृत्तित्वं वह्नेः स्वतः लभ्यते। वह्नि व्यापकः इति शब्द प्रयोग महिम्नैव। तर्हि इदानीं धूमाधिकरण वृत्ति यः वह्निः इति कथनस्य कः उपयोगः? तर्हि व्यापक धर्मे सामान्य धर्मे नागेश भट्टैः विशेष धर्मावच्छिन्न वृत्तित्व विशेषणं किमर्थं दत्तम् इति प्रश्नः। अस्य प्रश्नस्य समाधानं वर्तते शब्दाधिक्यात् अर्थाधिक्यम्। यदि सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्व विशेषणं न दत्तं स्यात् तदा एकाचो द्वे प्रथमस्य इति सूत्रस्य अजादेर द्वितीयस्य इति सूत्रेण बाधः न स्यात्। एकाचो द्वे प्रथमस्य इत्यस्य सूत्रस्य अजादेर द्वितीयस्य इति सूत्रेण बाधः भवति खलु? उरुणुनाभ उरुणु आच्छादने धातुः वर्तते, ततः लिट् लकारे प्रथम पुरुषे एकवचने अणलादेशे द्वित्वे कृते उरुणुनाभ इति रूपं भवति। इदानीं उरुणु अ इति स्थिते लिटि धातोरनभ्यासस्य इति सूत्रेण द्वित्वं करणीयं वर्तते। तत्र एकाचो द्वे प्रथमस्य इति सूत्रस्यापि अधिकारः अस्ति, अजादेर द्वितीयस्य इति सूत्रस्यापि अधिकारः वर्तते। एकाचो द्वे प्रथमस्य इति सूत्रेण धात्वयवस्य प्रथमस्य एकाचः द्वित्वं प्राप्तं वर्तते। अजादेर द्वितीयस्य इति शास्त्रेण अजादि धात्वयवस्य द्वितीय एकाच्त्व विशिष्टस्य द्वित्वं प्राप्तम् अस्ति। तदा एकाचो द्वे प्रथमस्य अधः सूत्रं प्रबाध्य अजादेर द्वितीयस्य इति सूत्रेण उरुणु घटक नु इत्यस्य द्वित्वं भवति। एवं खलु? तदा उरुणुनाभ इति रूपं सिद्धं भवति। अत्र यदि सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्वं विशेषणं न दीयेत तथा सति एकाचो द्वे प्रथमस्य इति शास्त्रस्य अजादेर द्वितीयस्य इति शास्त्रेण बाधः न स्यात्। कुतः इति चेत् बाधार्थं किम् अपेक्ष्यते?
यदि प्राप्ति और व्याप्य व्यापक भावमादाय यदि बाधा स्वीक्रियते तर्हि उद्देश्यतावच्छेदक संबंधयोः व्याप्य व्यापक भावः अपेक्षते। यदि धर्मयोर उद्देश्यतावच्छेदक धर्मयोर व्याप्य व्यापक भावम आदाय यदि बाधा उच्यते तर्हि उद्देश्यतावच्छेदक धर्मयोर मध्ये व्याप्य व्यापक भावः अपेक्षितः। उद्देश्यतावच्छेदक संबंधयोः व्याप्य व्यापक भावः बाध प्रयोजको भवतु अथवा उद्देश्यतावच्छेदक धर्मयोः व्याप्य व्यापक भावः बाध प्रयोजको भवतु उभयथापि समानाधिकरणयोरेव व्याप्य व्यापक भावः व्यधिकरणयोः व्याप्य व्यापक भावः न भवति। समानाधिकरणयोरेव व्याप्य व्यापक भावः व्यधिकरणयोः व्याप्य व्यापक भावः नास्ति। अत्र उद्देश्यतावच्छेदक धर्मयोः व्याप्य व्यापक भावः यदा उच्यते तदा स्वरूप संबंधः व्याप्यतावच्छेदक संबंधः व्यापकतावच्छेदक संबंधश्च भवति। अत्र एकाचो द्वे प्रथमस्य इत्येतत् शास्त्रीय उद्देश्यतावच्छेदकं व्यापकत्वेन अभिमतम्। अजादेर द्वितीयस्य इत्येतत् शास्त्रीय उद्देश्यतावच्छेदकं व्याप्यत्वेन अभिमतम्। तर्हि उभयोः सामानाधिकरण्यम् अपेक्षते न वा? येन संबंधेन? स्वरूप संबंधेन। यतोहि आद्गुणः वृद्धिरेचि इति स्थले अजव्यवहित पूर्वत्व विशिष्टावरणत्वं यजव्यवहित पूर्वत्व विशिष्टावरणत्वस्य स्वरूप संबंधेनैव व्यापकं वर्तते। अतः अत्रापि स्वरूप संबंधः एव लब्धः। अन्यत्र व्याप्य व्यापक भावः होढः दादेर् धातुर्घः तत्र धात्वयव हत्वं व्यापकं भवति स्वरूप संबंधेन दादि धात्वयव हत्वस्य। एवञ्च अत्रापि व्यापकतावच्छेदकः व्यापकं वर्तते धात्वयव हत्वं व्यापकतावच्छेदक संबंधः स्वरूप संबंधः व्याप्यं वर्तते दादि धात्वयव हत्वं व्याप्यतावच्छेदक संबंधः स्वरूप संबंधः। तर्हि ययोर्मध्ये व्याप्य व्यापक भावः अपेक्षते तत्र व्याप्यतावच्छेदकतया व्यापकतावच्छेदकतया च स्वरूप संबंधः बहुशः अस्माभिः दृष्टः। तर्हि अत्रापि सामानाधिकरण्य संपादनाय कः संबंधः ग्रहीष्यते? स्वरूप संबंधः। तर्हि उरुणुनाभ इत्यत्र धात्वयव प्रथमैकास्त्वं स्वरूप संबंधेन कुत्र अस्ति? फटफट बोल। धात्वयव प्रथमैकास्त्वं कुत्र वर्तते? उर् इत्यत्र। कुत्र अस्ति? उर् इत्यत्र वर्तते अथवा उ इत्यत्र अस्ति। यदि एकाच दुर्वचन न्यायेन उच्यते चेत एकाच्त्वम् उर् इत्यत्र। उर् न इत्यत्र तु भवितुं नार्हति यतोहि स्वरान्तरे व्यञ्जनानि उत्तरस्यैव। तर्हि उर् इत्यत्र धात्वयव प्रथमैकाच्त्वं स्वरूप संबंधेन वर्तते। अपवादत्वेन चिकीर्षितं शास्त्रमस्ति अजादेर् द्वितीयस्य इति शास्त्रं। तदीयोद्देश्यतावच्छेदकम् अजादि धात्वयव द्वितीयैकास्त्वं तच्च स्वरूप संबंधेन कुत्र अस्ति? नु इत्यत्र अस्ति। उभयोः सामानाधिकरण्यं जातम्। तर्हि व्याप्य व्यापक भावः भवितुं नार्हति। यतोहि कुतः इति चेत् व्यापकत्वं नाम तद्वन्निष्ठात्यन्ताभावः प्रतियोगित्वं। तत्पदेन अजादि धात्वयव द्वितीयैकास्त्वं तदधिकरणं नु तद्वृत्ति अत्यन्ताभावः स्वरूप संबंधेन प्रथमैकास्त्वं न वर्तते इति अभावः लब्धुं शक्यते। प्रथमैकास्त्वं स्वरूप संबंधेन कुत्र अस्ति? उर् इत्यत्र वर्तते, नु इत्यत्र नास्ति। अतः व्याप्याधिकरणे व्याप्यत्वेन अभिमतः धर्मः अजादि धात्वयव द्वितीयैकास्त्वं तदधिकरणं नु इति तत्र प्रथमैकास्त्वं स्वरूप संबंधेन नास्ति इति अभावः लब्धुं शक्यते न वा? तर्हि अत्यन्ताभाव प्रतियोगित्वमेव प्रथमैकास्त्वे आगतम्। अप्रतियोगित्वं नागतं चेत्
यदि सामानाधिकरण्यम न भवति चेत व्याप्यत्वेनाभिमत पदार्थाधिकरणे व्याप्यत्वेनाभिमत पदार्थ प्रतियोगिकात्यंताभावस्य लब्धत्वेन अत्यंताभाव प्रतियोगित्वमेव तत्रायाति इति कृत्वा व्यापकत्वमेव न घटते। तस्मात् समानाधिकरणयोरेव व्याप्य व्यापक भावः अंगीकरणीयः, व्यधिकरणयोः व्याप्य व्यापक भावः न भवति। तर्हि अत्र वै अधिकरण्यं जातम्। प्रथम धात्ववयव प्रथमस्य एक प्रथमैकास्त्वस्य अधिकरणं भिन्नम् अस्ति, अजादि धात्ववयव द्वितीयैकास्त्वस्य अधिकरणं भिन्नं वर्तते इति कृत्वा वै अधिकरण्यम् अस्ति, सामानाधिकरण्यं न वर्तते। सामानाधिकरण्याभावे व्याप्य व्यापक भावः न जातः। व्याप्य व्यापक भावाभावे सामान्य धर्मेण धात्ववयव प्रथमैकास्त्वं विशेष धर्मेण अर्थात व्याप्य धर्मेण अजादि धात्ववयव द्वितीयैकास्त्वं धर्तुं न शक्यते। अतः द्वितीयैकास्त्वावच्छिन्नोद्देश्यताक शास्त्रेण अजादिर् द्वितीयस्य इत्यनेन प्रथमैकास्त्वावच्छिन्नोद्देश्यताक शास्त्रस्य एकाचो द्वे प्रथमस्य इत्यस्य बाधः न स्यात्। तथा च उरुणु न विशति, उरुणु नाभ, ईर्षि शिष्यति इत्यादि स्थले द्वित्वा भावेन इष्ट रूपस्य सिद्धि न स्यात्। अतः सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्व विशेषणं दत्तम्। दत्ते च अस्मिन् विशेषणे उद्देश्यतावच्छेदकतावच्छेदक संबंध एव व्याप्यतावच्छेदकः व्यापकतावच्छेदकः भवति इति भ्रमस्य वारणं भवति। अयं भ्रमः स्वरूप संबंध एव उद्देश्यतावच्छेदक इत्युक्ते व्याप्यतावच्छेदक संबंधः व्यापकतावच्छेदक संबंधः ग्राह्य इति भ्रमः कुतः जातः? यतो हि बहुत्र अस्माभिः तथा दृष्टम्। किन्तु यदि वृत्तित्व विशेषणं दीयते चेत् स्वरूप संबंधेनैव व्यापकता व्याप्यता ग्राह्या इति भ्रमः न करणीयः, अपितु शब्दाधिक्यादर्थाधिक्यम् इति न्यायेन कालिकातिरिक्तेन येन केनापि संबंधेन व्यापकता व्याप्यता वा विवक्ष्यता। तर्हि अत्र यद्यपि स्वरूप संबंधेन द्वितीय एकास्त्वाधिकरणे नु इत्यत्र प्रथमैकास्त्वं न वर्तते, किन्तु स्वाश्रयोत्तरत्व संबंधेन स्वं प्रथमैकास्त्वं तदाश्रयः उर् तदुत्तरत्वं नु इत्यत्र अस्ति। अतः स्वाश्रयोत्तरत्व संबंधेन प्रथमैकास्त्वं नु इत्यत्र स्वाश्रय पूर्वत्व संबंधेन द्वितीयैकास्त्वं उर् इत्यत्र च वर्तते। स्वाश्रय पूर्वत्व संबंधेन द्वितीयैकास्त्वं प्रथमैकास्त्वाधिकरणे स्वाश्रयोत्तरत्व संबंधेन प्रथमैकास्त्वं द्वितीयैकास्त्वाधिकरणे नु इत्यत्र अस्ति। अतएव भूतौ कालिकातिरिक्तेन येन केनचित् संबंधेन व्याप्यता व्यापकता वा विवक्षणीया तेन स्वोत्तरत्वादिना संबंधेन आदि शब्दः उपात्तः। यदा प्रथमैकास्त्वं नु इत्यत्र आनेयं चेत् स्वाश्रयोत्तरत्व संबंधेन, यदि द्वितीयैकास्त्वमपि अत्र आनेतुं शक्यते सामानाधिकरण्य संपादनाय, तर्हि स्वाश्रय पूर्वत्व संबंधेन द्वितीयैकास्त्वं उर् इत्यत्र अस्ति, प्रथमैकास्त्वं स्वाश्रय उत्तरत्व संबंधेन नु इत्यत्र वर्तते। सामानाधिकरण्यं संघटते, अतः व्याप्य व्यापक भावः भवितुम् अर्हति। तर्हि सामान्य धर्मे विशेष धर्मावच्छिन्न वृत्तित्वं कालिकातिरिक्तेन येन केनापि संबंधेन व्याप्यता व्यापकता वा विवक्ष्यताम्। तथा सति अजादेर् द्वितीयस्य इत्यनेन शास्त्रेण एकाचो द्वे प्रथमस्य इति शास्त्रस्य बाधः सिद्ध्यति। अत्र कालिकातिरिक्तः स्वरूप संबंधः अस्ति न वा? कालिकातिरिक्तेन येन केनापि संबंधेन कालिकातिरिक्तः स्वरूप संबंधः अस्ति न वा? तर्हि तत्र स्वरूप संबंधेन व्यापकता व्याप्यता च अपेक्षते। अत्र व्याप्यता
स्वाश्रयोत्तरत्व संबंधेन। किम किम? हाँ, उर् इति एकः अंशः अस्ति, हाँ, प्रथमे काच्, हाँ, द्वितीयः एकाच् अस्ति, हाँ। उर्नु रेफसहितः खलु, न न न नु नदरसंहि न न अधुना द्वित्वं न भवति खलु। द्वित्व केवलं प्रथमैकास्त्वं द्वितीयैकास्त्वम् अत्र वक्तव्यं वर्तते। इत्युक्ते प्रथमत्व विशिष्टः अच वर्तते यस्मिन् समुदाये, तर्हि उर् इत्यत्र प्रथमत्व विशिष्टः अच अस्ति न वा? अस्ति। उर् न इति ग्रहीतुं न शक्यते, यतोहि स्वरान्तरे व्यञ्जनानि उत्तरस्यैव। नटभार यावत् व्यञ्जनानि भवन्ति अयं पक्षस्तु भाष्यकारैः दूषितः, अपितु स्वरान्तरे व्यञ्जनानि उत्तरस्य। अतः प्रथमैकाचः उर् न इत्यस्य अवयवः नकारः भवितुं नार्हति। परन्तु द्वितीयस्य एकाचः अवयवः रकारः भवितुं नार्हति वा? न यथा स्वरान्तरे व्यञ्जनानि उत्तरस्यैव तद्वत् स्वरान्तरे व्यञ्जनानि पूर्वस्यैव। न तत्र निषेधः अस्ति खलु, अतः मया पृष्टः। द्वित्वं न भविष्यति, सत्यम्। इदानीं प्रथमैकास्त्वं कुत्र वर्तते? नद्रा संयोगादयः इत्यनेन द्वित्वनिषेधः क्रियते। एकास्त्वं तु अस्ति, द्वितीयैकास्त्वं तु वक्तुं शक्यते खलु। अवगतं? द्वित्वं न। इदानीं द्वित्वं तु लिटि धातुरनभ्यासस्य इत्यनेन करणीयं वर्तते। इदानीं लिटि धातुरनभ्यासस्य इत्यस्यैव अर्थबोधः न भवति। कस्य एकाचः धात्ववयवस्य कस्य एकाचः द्वित्वं करणीयम्? इधर जो है ताने हुआ है एकाचो दो प्रथमस्य, एकाच को करो। उधर जो है ताने हुआ है अजादर द्वितीयस्य, द्वितीय एकाच को करो। ये घबराए हुआ है कि भैया तुम निर्णय कर दो किसको करूं, अभी निर्णय नहीं हुआ है। इस दोनों का अधिकार है लिटि धातुरन अभ्यासस्य में, और दोनों का अधिकार में जब तक संकोच नहीं होगा तब तक लिटि धातुरन अभ्यासस्य से द्वित्व नहीं होगा। नद्रा संयोगादयः अनेन द्वित्व निषेधः क्रियते खलु। एकास्त्वं कुत्र अस्ति, प्रथमैकास्त्वं कुत्र वर्तते इति तु निर्णयः न क्रियते। एवं नूनं संज्ञासूत्रयोर्मध्ये उत्सर्गापवाद भावः कारक प्रकरणे बहुत्र भवद्भिः दृष्टं खलु। कारक प्रकरणे इदानीम् एकं कारकम् अपवादत्वात् बाधित्वा अपरं कारकं प्रवर्तते खलु। गत्युपसर्ग संज्ञापवादः कर्म प्रवचनीय संज्ञा अस्ति, मूले एव अस्ति सिद्धांत कौमुद्यां। गत्युपसर्ग संज्ञापवादः, तर्हि इदानीं संज्ञयोर्मध्येपि उत्सर्गापवाद भावः, एवमेव परिभाषा सूत्रयोर्मध्येपि उत्सर्गापवाद भावः, विधि सूत्रयोर्मध्येपि उत्सर्गापवाद भावः, अधिकार सूत्रयोर्मध्येपि उत्सर्गापवाद भावः। अधिकार सूत्रयोर्मध्येपि उत्सर्गापवाद भावः भवितुम् अर्हति। अवगतं चेत् इतः परं श्वः किं किं भाष्यवचनमस्ति। नटभारे अत्र ईघ्राध्मोहो इति सूत्र भाष्ये अचीति किम जे घ्रियते यद्ध्मीयते इति प्रत्युदाहरण दान समये भगवता भाष्यकृता नट भार्यावत् व्यञ्जनानि भवन्ति इति पक्षं दूषयित्वा स्वरान्तरे व्यञ्जनानि उत्तरस्यैव अयं सिद्धान्तः कृतः। किं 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 स्वरान्तरे व्यञ्जनानि उत्तरस्य अस्ति, हाँ। एकं मात्रं व्यञ्जना नटभार्या पूर्व पक्षः नटभार्यावत् व्यञ्जनानि भवन्ति। हाँ, नटभार्यावत् व्यञ्जनानि भवन्ति इति पूर्व पक्षः। अतः व्यञ्जनस्य पूर्वेनापि सम्बन्धः तदनन्तरम् उत्तरेनापि सम्बन्धः भवितुम् अर्हति।
यथेप्सितम तद्वदेव दृष्टांत दार्ष्टान्तयोः स्वयमेव समन्वयः। दृष्टान्तः नटभार्या अत्र व्यञ्जनं दार्ष्टान्तः अतः समन्वयः स्वयमेव ऊहनीयः। तर्हि यथेप्सितम व्यञ्जनं पूर्वस्यापि अवयवः परस्यापि अवयवः भवितुमर्हति इति पूर्वपक्षे प्राप्ते स्वरान्तरे व्यञ्जनानि उत्तरस्यैव। अतः नु इत्यत्र अन्यः स्वरः वर्तते, अन्यः स्वरः वर्तते, तस्मात् तत्र नकारः उ इत्यनेनैव संबध्यते, उर घटक उकारेण न संबध्यते। जाग्री अत्र गकारः आकारेण न संबध्यते यतोहि स्वरान्तरं ग्रि इत्यत्र ऋकारः वर्तते। दरिद्रा धातु अस्ति खलु, दरिद्रा दरिद्रा अत्र इका दरि शब्दावयव इकारेण सह दकार रेफयोः संबंधः न वर्तते, स्वरान्तरम् अस्ति आकारः दरिद्रा इत्यत्र। अतः स्वरान्तरे व्यञ्जनानि उत्तरस्यैव। तदा एव अचिति किं जे घ्रियते द्यध्मीयते इति प्रत्युदाहरणं संगच्छते। कार्यम् अनुभवन् हि कारी निमित्ततया नाश्रीयते। अस्याः दुर्वचने चिति सूत्रभाष्ये ध्वनितैषा इति मूले अस्ति खलु। ध्वनन प्रकारमाह अचिति किं जे घ्रियते द्यध्मीयते। किम दकारः द्वितीय रि अत्र केवलं स्वरान्तरे व्यञ्जनानि उत्तरस्यैव इत्युक्ते द अस्ति खलु। तर्हि रि इत्यत्र यः रेफ इकारः वर्तते, इकारेण सह रेफ एव संयुज्यते। पुनः द्रा इत्यत्र दकारः रेफो वा न संयुक्तो भवति। कुतः? स्वरान्तरे दरि इत्यत्र यः स्वरः वर्तते इकारः, तस्मात् भिन्नः स्वरः द्रा इत्यत्र आकारः वर्तते। न दरि कुतः? किं किं? न न न न न दकारः आकारेण सह संबध्यते। स्वरान्तरे अन्यः अस्तु, किन्तु अन्यः स्वरान्तरः वर्तते न वा? यदि एकेन व्यञ्जनेन साकं पूर्वस्य अचः संबंधः जातः, तदुत्तर व्यञ्जनानां तदुत्तर स्वरेण सह संबंधः किम्? उत्तरस्यैव। किं किम्? न मया किमुच्यते, स्वरान्तरे व्यञ्जनानि उत्तरस्य अयं नियमः अस्ति। तैः आशङ्कितं रेफ विशिष्टस्य र नु इत्यस्य द्वित्वं भवति अथवा नु इत्यस्य द्वित्वं वा भवति। तदा मया उक्तम् उर् इति विहाय नु इत्यस्यैव द्वित्वं, यतोहि द्वित्वकाले तु नद्रा संयोगादयः इति निषेधः प्रवर्तते। किन्तु यदा द्वितीयैकास्त्वं वक्तव्यं तदा तु र नु इत्यत्र द्वितीयैकास्त्वं न, अपितु नु इत्यत्रैव द्वितीयैकास्त्वं वर्तते। उर् इत्यत्र प्रथमैकास्त्वम्। एवं खलु। यदि अत्र क्लेशम् अनुभवन्ति चेत् नु उ इत्यत्र प्रथमैकास्त्वं, प्रथमैकास्त्वम् उच्यते चेत् उ इत्यत्र व्यपदेशिवद्भावेन प्रथमः अच अवयवः यस्य, तर्हि व्यपदेशिवद्भावेन वक्तव्यः स्यात्, व्यपदेशिवद्भावः करणीयः स्यात्। उर् इत्यत्र प्रथमैकास्त्वम् अस्ति चेत् व्यपदेशिवद्भावः न करणीयः। यदा द्वौ वर्णौ भवतः तदा बहुव्रीहि समासः सुतरां सिद्धः भवति खलु। एक एव स्यात् तदा व्यपदेशिवद्भावः। अस्तु, प्रार्थनां कृत्वा सभां समापयामः। इसके आगे कल फिर विचार होगा, चिंता मत कीजिए। ओम शांति शांति शांति। हरि ओम तत्सत्। श्री राम कृष्णार्पणमस्तु।
यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां सा